श्रीगायत्री स्तवराजः। अस्य श्रीगायत्री स्तवराजस्तोत्रमहामन्त्रस्य विश्वामित्रऋषिः सकलजननी चतुष्पदा श्रीगायत्री परमात्मा देवता सर्वोत्कृष्टं परं धाम। प्रथमपादो बीजं, द्वितीयः शक्तिः, तृतीयं कीलकं, दश प्रणवसंयुक्ता सव्याह्यतिका, तुरीयपादो व्यापकं। मम धर्मार्थकाममोक्षार्थे जपे विनियोगः न्यासं कृत्वा ध्यायेत्। अथ ध्यानं गायत्रीं वेददात्रीं शतमकफलदां वेदशास्त्रैकवेद्यां चिच्छक्त्रीं ब्रह्मविद्यां परमशिवपदां श्रीपदं वै करोति। सर्वोत्कृष्टं पदं तत्सवितुरनुपदान्ते वरेण्यं शरण्यं भर्गो देवस्य श्रीमह्यभिदधति धियो यो नः प्रचोदयात्। इत्योर्वतेजः साम्राज्यबीजं प्रणवं त्रिपादं सव्यापसव्यं प्रजपेत् सहस्रकं सम्पूर्णकामं प्रणवं विभूतिं तथा भवेद्वाक्यविचित्रवाणी। शुभं शिवं शोभनमस्तु मह्यं सौभाग्यभोगोत्सवमस्तु नित्यं। प्रकाशविद्यात्रयशास्त्र सर्वं भजेन्महामन्त्रफलं प्रिये वै। ब्रह्मास्त्रं ब्रह्मदण्डं शिरसि शिखिमहात् ब्रह्मशीर्षं नमोऽन्तं सूक्तं परायणोक्तं प्रणवमत महावाक्यसिद्धान्तमूलं। तुर्यं त्रीणि द्वितीयं प्रथममनुमहावेदवेदान्तसूक्तं नित्यं स्मृत्यानुसारं नियमितचरितं मूलमन्त्रं नमोऽन्तम्। अस्त्रं शस्त्रहतं त्वघोरसहितं दण्डेन वाजीहतं चादित्यादिहतं शिरोऽन्तसहितं पापक्षयार्थं परं तुरान्याति विलोममन्त्रपठनं बीजं श्रीकान्तोद्वकं नित्यं कालनियम्य विप्रविबुधुषां किं दुष्कृतं भूसुरान् नित्यं मुक्तिप्रदं नियम्य पवनं निर्घोषशक्तित्रयं सम्यक् ज्ञानगुरुपदेशविधिवदेवीं शिखां तामपि षट्यैकौत्तरसङ्घायुनुगत सौष्णुमादिमार्गत्रयीं ध्याये नित्यसमस्तवेदजननीं देवीं त्रिसन्ध्यामयीं गायत्रीं सकलागमार्थविदुषां सौरस्य बीजेश्वरीं सर्वान्माय समस्तमन्त्रजननीं सर्वज्ञधामेश्वरीं ब्रह्मादित्रय सम्पुटार्थकरणीं संसारपारायणीं सन्ध्यां सर्वसमानतन्त्रपरया ब्रह्माणुसन्धायिनीं एकद्विचतुः समानगणना वर्णाष्टकं पादयोः पादादौ प्रणवादिमन्त्रपठने मन्त्रत्रयी सम्पुटां सन्ध्यायां द्विपदं पठेत् परतरं सायं तुरीयं युतं नित्यानित्यमनन्तकोटिफलदं प्राप्तं नमस्कुर्महे। ओजोऽसीति सहोऽस्यहो बलमसि भ्राजोऽसि तेजस्विनी वर्चस्वी सविताग्रिसोममृतं रूपं परं धीमहि देवानां द्विजवर्यतां मुनिगणे मुक्त्यर्थिनां शान्तिना मोमित्येकमृचं पठन्ति यामिनुं यं यं स्मरेत् प्राप्नुयात्। ओमित्येकमजस्वरूपमलम् अमलं तत्सप्तदा भाजितं तारं तन्त्रसमन्वितं परतरे पादत्रयं गर्भितम् आपो ज्योतिरसोऽमृतं जनमहं सत्यं तपः स्वभुव भूयो भूय नमामि भूर्भुव स्वरो मेतेर्महामन्त्रकम् आदो विन्दुमनुस्मरन् परतरे बाला त्रिवनोच्चरन् व्याहत्यादि सबिन्दुयुक्त त्रिपददातारत्रयं तुर्यकम् आरोहादवरोहतक्रमगता श्रीकुण्डलितं स्थिता देवी मानसपङ्कजे त्रिनयना पञ्चानना पातु मां सर्वे सर्ववशे समस्तसमये सत्यात्मिके सात्विके सावित्रे सावितात्मिके शशियुते साङ्गायनी गोत्रजे सन्ध्या त्रीण्युपकल्प्य सङ्ग्रहविधिः सन्ध्याभिधानामके गायत्री प्रणवादिमन्त्रगुरुणा सम्प्राप्य तस्मै नमः। क्षेमं दिव्यमनोरथाः परतरे चेतः समाधीतां ज्ञानं नित्यवरेण्यमेतदमलं देवस्य भर्गोधियन् मोक्षश्री विजयार्तिनोत सवितुः श्रेष्ठं विधिस्तत्पदं प्रज्ञामेदं प्रचोदयात् प्रतिदिनं यो नः पदं पातु मां सत्यं तत्सवितुर्वरेण्यविरलं विश्वादिमायात्मकं सर्वाद्यं प्रतिपादपादरमया तारं तथा मन्मथं
तुर्यान्यत्रितयं द्वितीयमपरं सव्याहयतिं सर्वान्माय मनोन्मणिं मनसिजां ध्यायामि देवीं पराम् आदौ गायत्री मन्त्रं गुरुकृतनियमं धर्म कर्मानुकूलं सर्वाद्यं सारभूतं सकलमनुमयं देवतानामगम्यं देवानां पूर्वदेवं द्विजकुलमुनिभिः सिद्धिविद्याधरैः को वा वक्तुं समर्थस्तव मनुमहिमाबीज राजादिमूलं गायत्रीं त्रिपदां त्रिबीजसहितां त्रिव्याह्यतिं त्रिपदां त्रिब्रह्मा त्रिगुणा त्रिकालनियमां देवत्रीं तां परां शङ्खादित्रयरूपिणीं त्रिनयनां मातृत्रयीं तत्परां त्रैलोक्यत्रिदश त्रिकोटिसहितां सन्ध्यां त्रयीं तां नुमः ओमित्येतन्त्रिमात्रा त्रिभुवनकरणं त्रिस्वरं वह्निरूपं त्रीणि त्रीणि त्रिपादं त्रिगुणगुणमयं त्रिपुरान्तं त्रिसूक्तं तत्त्वानां पूर्वशक्तिं द्वितयगुरुपदं पीठयन् प्रात्मकं तं तस्मादेतत्त्रिपादं त्रिपदमनुसरं त्राहि मां भो नमस्ते स्वस्ति श्वद्धातिमेधा मतिमधुरः संशयः प्रज्ञकान्ति विद्या बुद्धिर्बलं श्रीरतुलधनपतिः सौम्यवाक्यानुवृत्तिः मेधा प्रज्ञा प्रतिष्ठा मृदुपतिमधुरा पूर्णविद्याप्रपूर्णं प्राप्तं प्रत्यूषचिन्त्यं प्रणवपरवशात् प्राणिनां नित्यकर्म पञ्चाशद्वर्णमध्ये प्रणवपरयुते मन्त्रमाद्यं नमोऽन्तं सर्वं सव्यापसव्यं शतगुणमभितो वर्णमष्टोत्तरं ते एवं नित्यं प्रजप्तं त्रिभुवनसहितं तुर्यमन्त्रं त्रिपादं ज्ञानं विज्ञानगम्यं गगनसुसदृशं ध्यायते यः समुक्तः आदिच्छान्तसबिन्दुयुक्तसहितं मेरुं चकारात्मकं व्यस्ताव्यस्तसमस्तवर्गसहितम् आदिच्छान्तसबिन्दुयुक्तसहितं मेरुं चकारात्मकं व्यस्ताव्यस्तसमस्तवर्गसहितं पूर्णं शताष्टोत्तरं गायत्रीं जपतां त्रिकालसहितां नित्यं सनैमित्तिकम् एवं जाप्यफलं शिवेन कथितं सद्भोगमोक्षप्रदम् सप्ताव्याहति सप्ततारविकृति सत्यं वरेण्यं धृतिः सर्वं तत्सवितुश्च धीमहि महाभर्गस्य देवं भजे दाम्नो धाम समाधिधारणमहान् श्रीमत्पदं ध्यायते ॐ तत्सर्वमनुप्रपूर्णदशकं पादत्रयं केवलं विज्ञानं विलसद्वेकवचसः प्रज्ञानुसन्धारिणीं श्रद्धा मेध्ययशः शिरः सुमनसः स्वस्ति श्रियं त्वां सदा आयुष्यं धनधान्यलक्ष्मीमतुलं देवीं कटाक्षं परं तत्काले सकलार्थसाधनान् महान् मुक्तिर्महत्वं पदं पृथ्वी गन्धोर्चनायां नभसि कुसुमता वायुधूपप्रकाशोर्वह्निर्दीपप्रकाशो जलममृतमयं नित्यसङ्कल्पपूजा एतत्सर्वं निवेद्यं सुखवसति ह्यदि सर्वदा दम्पतीनां तं सर्वज्ञशिवं कुरुष्व ममता नाहं त्वया ज्ञेयसि सौम्यं सौभाग्यहेतुं सकलसुखकरं सर्वसौख्यं समस्तं सत्यं सद्भोगनित्यं सुखजनसुखदं सुन्दरं श्रीसमस्तं सौमङ्गल्यं समग्रं सकलशुभकरं स्वस्तिवाचं समस्तं सर्वाद्यं सद्विवेकं त्रिपदपदयुगं प्राप्तुमद्या समस्तं गायत्रीपदपञ्च प्रणवध्वन्तं त्रिधा सम्पुटं ष्टुष्ट्यादिक्रममन्त्रजाप्यदशकं देवी पदं क्षुत्रयं मन्त्रादिस्थितिकेषु सम्पुटमिदं श्रीमातृकावेष्टितं वर्णात्यादिविलोममन्त्रजपनं संहारसम्मोहनं भूराद्यं भूर्भुवस्व श्रीपदपदयुतं त्रयक्षमाद्यान्तयोज्यं सृष्टिस्थित्यन्तकार्यं क्रमशिखिसकलं सर्वमन्त्रं प्रशस्तं सर्वाङ्गं मातृकानां मनुमयवपुषं मन्त्रयोगं प्रयुक्तं संहारं चादिवर्णं वसुशतगणनं मन्त्रराजं नमामि विश्वामित्रमुदाह्यतं हितकरं सर्वार्थसिद्धिप्रदं स्तोत्राणां परमं प्रभातसमये पारायणं नित्यशः वेदानां विधिवादमन्त्रसकलं सिद्धिप्रदं सम्पदां सम्प्राप्नोति परत्र सर्वसुखदं चायुष्यमारोग्यताम् इति श्री विश्वामित्र कुतश्री गायत्री स्तवराजः।